श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुम ज्ञानदम शांत रूपिणम श्रीचंद्रशेखर गुरुम प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। अभिसिद्ध्वा अजिगादस्य शत्रून् विदिग्मेण वृषभेण पुरोभेद संवज्रेणासृजद्वृत्रमिन्द्रः प्रस्वामतिमतिरच्छाशदानः विष्णुम् देवम् वरुणमोदये भगम् मेधसा देवावपयाय जध्वम् तानो यज्ञमागतम् विश्वधेना प्रजावदस्मे द्रविणे हधत्तम् मेधसा देवावपयाय जध्वम् विष्णुम् च देवम् वरुणम् च राजिम् तानो अमीवा अपबाधमानौ इमै यज्ञम् जुषमानावुपेदम् विष्णो वरुणा युवमध्वराय नः विषेजनाय महि शर्म यच्छतम् दीर्घप्रयज्यो हविषावृधाना ज्योतिषाराधीर्दहतन्तमागुंसि ययो रोजसास्कभिदारजागुंसि वीर्येभिर्वीरतमाशविष्ठा यापद्येते अप्रतीप्ता सहोभिः विष्णो अगन्वरुणा पूर्वहूतौ विष्णो वरुणावभिषस्ति पावाम् देवाय जन्त हविषा घृतेन अपामीवागुंसे धतगुम् रक्षसश्च अथा धत्कै यजमानाय शय्योः अगो होम च वृषभा सुप्रतोर्ति देवानाम् देवतमाशतिष्ठा विष्णो वरुणा प्रतिहर्यदन्नः इदन्नरा प्रयतमोदये हविः महीनद्या वा पृथिवी इह ज्येष्ठे रुचा भवता गोषु जयद्भिरर्कैः। ॐ